श्रीराम समर्थ. सूर्यनमस्कार प्राणायाम प्रशिक्षण वर्गस्य समाप्ति साधना श्राव्य सांद्रमुद्रिका. सांद्रमुद्रिका पुस्तकसहिता. राष्ट्रगुरुणा समर्थ रामदास स्वामिना रथसप्तम्या शुभमुहूर्ते महाराष्ट्रराज्ये नासिकनगरे नंदिनी गोदावर्यो संगमे आगरटाकळी क्षेत्रे सूर्योपासनायाः अर्थात गायत्री मंत्रं तथा च सूर्यनमस्काररूपेण तपम् आरब्धम्. सूर्यनमस्कार प्राणायाम प्रशिक्षण वर्गः प्रतिशनिवासरं सायंकाले 6:30 तः 8:30. सूर्यनमस्काराणां धार्मिक अधिष्ठानं तथा च प्रात्यक्षिकस्य पूर्वसज्जता. रविवासरतः बुधवासरं यावत् प्रात्यक्षिकम् अभ्यास च. प्रभाते 6:30 तः 8:30. सूर्यनमस्काराणां पञ्चसूत्राणि. 1. स्नायूनां शक्ति तेषाम् आतनक्षमतायाम् उपरि अवलम्बिता, न तु आकारे भारे च. 2. यत्र यत्र मन एकाग्रं भवति तत्र तत्र ऊर्जा अर्थात शक्तिः निर्मिता भवति. 3. यावन् मात्रया स्नायवः श्रमं कुर्वन्ति तावन् मात्रया प्राणवायो पोषणम् आवश्यकम्. 4. सूर्यनमस्कारेषु 95% अपि अधिकाः स्नायवः कार्यरताः कर्तुं शक्यन्ते. 5. सूर्यनमस्काराणां परिणामविषये प्रतिदिनाचरणे सत्वरं प्रतीति अनुभवितुं शक्यते. सूर्यनमस्कारः इति स्वयं साधना अस्ति. सा स्वस्य व्यक्तिगतसाधना अस्ति. सा स्वयमेव अर्थात् आत्मारामात् अध्ययनीया. शरीरस्थाने ऊर्जाचक्राणि आत्मारामस्य आद्यप्रतिनिधिरूपाणि. प्रत्येकम् आसनान्तर्गतम् ऊर्जाचक्रं तस्मिन् आसने अस्मानं मार्गदर्शनं करोति. सूर्यनमस्कार साधनायाम् आत्मारामाः एव अस्माकं हितैषीन् मार्गदर्शक सद्गुरु च भवति. तं प्रति सम्पूर्णतया अनुसन्धानेन एषा साधना नित्यनेमेन करणीया. श्री सूर्यस्थान समर्थ विद्यारोग्य केंद्रे प्रतिसप्ताहे 5 दिनात्मक सूर्यनमस्कार प्राणायाम प्रशिक्षण वर्ग भवति. सूर्यनमस्कार साधना भारतीया पुरातना साधना अस्ति. सा आत्मारामात् अध्येतुं कानिचन प्राथमिकानि कौशल्यानि आवश्यकानि. एतेषां कौशल्यानाम् अभ्यासः प्रशिक्षणवर्गे कारणीयः भवति. संस्थया प्रकाशितं सूर्यनमस्कारविषयकं कार्यपुस्तकम् अस्य प्रशिक्षणवर्गस्य पाठ्यपुस्तकम् अस्ति. तथा च सूर्यनमस्कारसङ्केतस्थलं, सूर्यनमस्कारभित्तिपत्रकं, भवद्भिः श्रूयमाणा श्राव्यसान्द्रमुद्रिका एतानि सन्दर्भसाधनानि. सूर्यनमस्कार साधनायाः प्रगतप्रशिक्षणार्थम् एषः आरम्भः. साधनायां सातत्यस्य आधारः. भवतां दैनिक साधना अखण्डितरूपेण भवतु, एतदर्थम् एष प्रयत्नः. सूर्यनमस्कार साधनायां श्रद्धा निरन्तरतायाः सहनशीलतां च अवलम्बताम्. तथैव भवतां मन ददतु. तदर्थं शरीरस्य सहायतां स्वीकुर्वन्तु. ब्रह्मकर्मान्तर्गतं समाविष्टम् एतत् नित्यकर्मम् आरम्भन्तु. प्रकाशकः श्री सूर्यस्थान समर्थ विद्यारोग्य केंद्रं नासिक. संस्कृत भाषांतरं सौ भाग्यश्री अभय देशपांडे पुणे. ध्वनिमुद्रणं श्री जयंत ठोंबरे. इमेज ॲड डिजिटल रेकॉर्डिंग स्टुडिओ नासिक. प्रपाठक श्री सुभाष खर्डेकर.
संस्थयाः संस्थापक अध्यक्षः। हस्तौ त्रिवारं मस्तकोपरि भ्रामयतु। हस्तौ नमस्कारस्थित्यां स्थापयतु। वामहस्तः स्थिरः भवतु। दक्षिणहस्तेन एकवारम् उच्चैर्करतालं करोतु। पुनरेकवारं, तृतीयवारम्। इदानीं दक्षिणहस्तं स्थिरं करोतु। वामहस्तेन एकवारम् उच्चैर्करतालं करोतु। पुनरेकवारं, तृतीयवारम्। केवलं 30 करतालाः। नमस्कारस्थितिः धारयतु। हस्तौ अधोमण्डले भवतु। हस्तौ परिभ्राम्य करतालान् कुरु। करतालसमये समग्रं हस्ततलम् उपयुज्य मुखेन हुङ्कारं कुरु। ग्रीवा सरला स्थापय। 30 करतालानन्तरं हस्तौ नमस्कारस्थित्यां धारयतु। हुङ्कारः प्राणायामस्य आरम्भः। एषः हुङ्कारः उदरे व्यक्तः भवति। हुङ्कारेण पार्श्वभागं शिथिलं कर्तुं शक्यते। यदि पार्श्वभागः शिथिलः तर्हि एव मर्मस्थानस्पन्दनानि तान् अवयवप्रति प्राप्स्यन्ति। प्रकारभेदः प्रारम्भः। ऊर्ध्वमण्डले हस्तौ परिभ्राम्य करतालान् करोतु। संपूर्ण हस्ततलम् उपयुज्यतु। मुखेन हुङ्कारं वदतु। ग्रीवां सरलां धरतु। 30 करतालानन्तरं हस्तौ नमस्कारस्थित्यां स्थापयतु। प्रकारभेदाः प्रारम्भः। हस्तौ दूरे नीत्वा रभसा परस्पर आघातं करोतु। पंचदश करतालानन्तरं वेगं वर्धयतु। श्वास करताल हुङ्कारेषां तालस्खलने वेगं न्यूनीकरोतु। तिष्ठतु। हस्तौ नमस्कारस्थित्यां स्थापयतु। प्रकारभेदः प्रारम्भः। दृढं श्वसतु। केवलम् अङ्गुलिभिः करतालान् करोतु। पार्श्वभागं शिथिलं भवतु। संख्या गणयन् त्वरया वेगेन करतालान् करोतु। 4 4 4 2 च एतादृश खण्डशः करतालान् करोतु। प्रत्येकखण्डानन्तरं किञ्चित् कालं तिष्ठतु। स्थगनसमये मा श्वसतु। एकस्मिन् श्वासे 12+ करतालाः करणीयाः।
मंत्रोच्चारण प्राणायामस्य एषः प्रारंभः अस्ति। ए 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 ओ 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 दृढं श्वसतु। ई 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 पा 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 सा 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 चा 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 पा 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 उ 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 दा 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 रा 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 रा। एकादशवारं यदि क्रिया कृता अस्ति तर्हि तिष्ठतु। निमीलितपक्ष्मोपरि त्रिवारं मृदुतया मध्यमां परिभ्रामयतु। हस्तो मुखोपरि स्थापयतु। स्पन्दनानि संक्रामयतु। प्रकारभेदः प्रारम्भः। दृढं श्वसतु। दक्षिणहस्तस्य पञ्चाङ्गुल्यः एकत्रीकरोतु। वामहस्ततले आघातान् करोतु। पार्श्वभागाः शिथिलः भवन्तु। चत्वारि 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 द्वे च एतादृश खण्डशः करतालान् करोतु। ए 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 दृढं श्वसतु। ओ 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 दृढं श्वसतु। ई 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 चा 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 पा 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 सा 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 ता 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 उ उ उ उ उ उ उ उ उ दा एकादशवारम् एतां क्रिया करोतु। तिष्ठतु। अधुना दक्षिणहस्ततले आघातान् करोतु। दशवारं क्रियां करोतु। ए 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 श्वास घ्या। ओ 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 श्वास घ्या। ई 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 चा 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 पा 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 सा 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 ता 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 उ उ उ उ उ उ उ उ उ दा हस्तो मुखे स्थापयतु।
स्पंदनानि संक्रामयतु। सर्वांगप्रबोधनं दीर्घं श्वसतु। उरसी निरोधतु। समग्रम अवधानं क्रियानुसारं भवतु। प्रत्येक क्रियासमये पार्श्वभागः शिथिलः भवतु। क्रियायाः प्रारम्भः जानुद्वयान्तर्भागे शिथिलीकरोतु। पदतलाभ्यां भूमिम् आपीडयतु। गुटिकाः पिण्डिकाः आततिं स्वीकरोतु। उरसः स्नायवः कठिनीभूताः सन्ति। इदानीं स्वाधिष्ठान चक्रस्य स्नायवः गभीराः दृढीकरोतु। पार्श्वभागः शिथिलः करोतु। अनाहतचक्रस्य स्नायून् दृढीकरोतु। विशुद्धचक्रस्य स्नायवाः दृढीकरोतु। कुर्पुरौ मणिबन्धौ मुष्टि दृढीकरोतु। अपादमस्तकं सर्वान् स्नायून् गाढं दृढीकरोतु। अखिलं शरीरं गाढं दृढीकृतस्थित्यां निरोधतु। पार्श्वभागाः शिथिलः करोतु। तिष्ठतु। मुखम् उद्घाट्य सम्पूर्णं श्वासं खण्डद्वये ध्वनिसहितं बहिः क्षिपतु। तिष्ठतु। त्रिवारं सामान्यं श्वसनं भवतु। एषा समग्रा क्रिया द्विवारं करोतु। सूचना न सन्ति। सूर्यनमस्काराणां त्रीणि वैशिष्ट्यानि। एकं प्राणतत्वम् अर्थात् प्राणवायुः सूर्यनमस्काराणां प्राणसामर्थ्यम् अस्ति। द्वे शरीरान्तर्गत ऊर्जाचक्रं तस्य आसनस्य आधारः अस्ति। त्रीणि वायुः अर्थात् मरुत सूर्यनमस्काराणां शारीरिकशक्ति अस्ति। सूर्यनमस्कारः संकल्पश्लोकः। ओम आचम्य प्राणानायम्य विष्णुर्विष्णुर्विष्णुः अद्य पूर्वोच्चारित एवं गुणविशेषण विशिष्टायां शुभपुण्यतिथौ मम शरीरे आरोग्यता प्राप्त्यर्थं श्री सविता सूर्यनारायण प्रीत्यर्थं त्रीन् सूर्यनमस्कारान् करिष्ये। सूर्यनारायणस्य प्रार्थना। ध्येय सदा सवितृ मंडल मध्यवर्ती नारायण सरसिजासन सन्निविष्टाः। केयूरवान मकर कुंडलवान किरीटी हारी हिरण्यमय वपुर्धुत शंखचक्राः। सूर्यनमस्काराणां सज्जता स्थिति। चरणौ सन्निधौ। पादमूलेन सह पादमूलं पादांगुष्ठेन सह पादांगुष्ठः। हस्तौ नमस्कारस्थित्याम्। प्रथमविभागः 3+1 सूर्यनमस्कारः। सूर्यनमस्काराणाम् आचरणसमये यथा स्नायुशक्ति एव आततिं भारं च प्रयोजयतु। स्नायुवेदनां विना साधना पूर्णी कर्तव्या। एतत् प्रतिदिनस्य अस्माकं प्रथमम् उद्दिष्टम्। न तु आदर्श सूर्यनमस्काराः। एतत् दृढं मानसि कर्तव्यम्। शरीर संचलनाय अर्थात वार्मिंग अप कृते प्रत्येक विभागे वर्तमानान् प्रथमत्रीन् सूर्यनमस्कारान् समन्त्रकम् आचरतु। प्रथम गणस्थं चतुर्णां कौशल्यानाम् उपयोजनं कृत्वा
प्रतिदिनं 4 गुणितं 3 अधिकं 1 सूर्यनमस्काराः न्यूनात् न्यूनं सप्ताहत्रयं करोतु। श्राव्यसान्द्रमुद्रिका इति पुस्तकस्य सन्दर्भरूपेण आश्रयतु। ॐ मित्राय नमः। प्रथम सूर्यनमस्कारस्य तंत्रम्। श्वासस्य आदानं प्रदानं यदा भवति तदा आसनान्तर्गतां श्वासप्रणाल्याम् अवलोकयन् प्रत्येका कृति करणीया। 1 उच्छ्वसतु, 2 श्वसतु, 3 उच्छ्वसतु, 4 श्वसतु, 5 उच्छ्वसतु, 6 कुम्भकं करोतु, 7 श्वसतु, 8 उच्छ्वसतु, 9 श्वसतु, 10 उच्छ्वसतु, 11 कुम्भकं करोतु, 12 सामान्य स्थितिः। ॐ रवये नमः। द्वितीय सूर्यनमस्कारस्य तंत्रम्। श्वासप्रणाल्याम् अवलोकयन् आसनस्थम् ऊर्जाचक्रम् अवलोकयन् तत्रस्थाः सर्वस्नायवः कार्यरताः कुर्वन् प्रत्येका कृति करणीया। 1 अनाहतं चक्रं प्रति अवधानं भवतु, 2 विशुद्धचक्रं, 3 स्वाधिष्ठानचक्रं, 4 आज्ञाचक्रं, 5 विशुद्धचक्रं, 6 मणिपूरचक्रं, 7 स्वाधिष्ठानचक्रं, 8 विशुद्धचक्रं, 9 आज्ञाचक्रं, 10 स्वाधिष्ठानचक्रं, 11 अनाहतचक्रं, 12 अनाहतम् आज्ञा विशुद्धचक्राणि। ॐ सूर्याय नमः। तृतीय सूर्यनमस्कारस्य तंत्रम्। श्वासप्रणाली प्रति तथा ऊर्जाचक्रं प्रति अवधानं दातव्यम्। आसने अंतर्भूता प्रत्येक कृति समये दृष्टि स्थिरा भवितव्या, नेत्र स्नायु कार्यरताः करणीयाः। 1 दृष्टिः सूर्यं प्रति पूरतः, 2 दृष्टिः हस्ताङ्गुलीः प्रति, 3 अनाहतचक्रं प्रति, 4 आकाशे पृष्ठतः, 5 भूमौ समकोणे, 6 मणिपूरचक्रं प्रति, 7 आकाशे पृष्ठतः, 8 पादाङ्गुष्ठौ प्रति, 9 आकाशे पृष्ठतः, 10 अनाहतचक्रं प्रति, 11 सूर्य प्रति पुरतः, 12 अंतर्यामी। इदानीं किंचित विरामः। प्रथमभागस्थिते चतुर्णां सूर्यमन्त्राणां चिन्तनं कुर्मः। चिन्तनसमये दीर्घश्वसनम् अविरामेण भवतु। हस्तौ कटिप्रदेशे स्थापयतु।
ओम मित्राय नमः। मित्रम अर्थात सखा। कुरुक्षेत्रे युद्धभूम्याम् अर्जुनस्य रथस्य सारथ्यं सखा हरिणा कृतं। तद्वत् एषा नारायणः प्रतिसूर्यनारायणः मम आयुष्यस्य सारथ्यं कुर्यात्, भवसागरं पारं कर्तुं मार्गदर्शनं कुर्यात्। एतदर्थं हे प्रभो सूर्यनारायण अहं तुभ्यं प्रार्थये। अविरामेण दीर्घश्वसनम्। ओम रवये नमः। रवि इति शब्दस्य अर्थं तेजः, प्रकाशः, धवलकीर्तिः। निराञ्जनस्य ज्योतिः तथा च यज्ञकुण्डस्य अग्निः अथवा शरीरस्य जठराग्निः, मुखस्थं तेज च, एतानि सर्वाणि सूर्यतेजस एव आविष्काराणि। सूर्यनारायणस्य तेजोगुणानाम् अंशप्राप्तिः मह्यं भवेत्, एदर्थे अहं प्रार्थये। अविरामेण दीर्घश्वसनम्। ओम सूर्याय नमः। सूर्य इति शब्दस्य अर्थं शक्ति, उष्णता, ऊर्जा, कार्यक्षमता च इति अस्ति। हे प्रभो सूर्यनारायण, जनता जनार्दनस्य सेवायै, सूर्यधर्मस्य आचरणाय तथा च सूर्य ऊर्जा शक्तेः सम्पादनाय अहं प्रार्थये। अविरामेण दीर्घश्वसनम्। ओम भानवे नमः। भानु इति शब्दस्य अर्थं प्रकाशप्रभा, ज्ञानप्रभा, तेजप्रभा च इति अस्ति। अन्धकारः अज्ञानस्य प्रतीकं तथा च प्रकाशः ज्ञानस्य प्रतीकम्। तीक्ष्णबुद्धिरूपी अस्त्रेण मनोविकारेषु निरन्तरविजयार्थम् अहं प्रार्थये। इतः परं चतुर्णां सूर्यमन्त्राणां चिन्तनम् अग्रिमभागे कुर्मः। ओम भानवे नमः। एनं चतुर्थं सूर्यनमस्कारं वयं नियन्त्रितगत्या कुर्मः। प्रत्येक आसनसमये श्वसनप्रक्रियां प्रति, ऊर्जाचक्रं प्रति तथा च दृष्टिं प्रति अवधानं ददातु। चतुर्थसूर्यनमस्कारस्य तन्त्रं पालयतु। पार्श्वभागं शिथिलं भवतु। कुतः शिथिलं भवति इति निरीक्षतु। ओम मित्राय नमः। उच्छ्वसतु। अनाहत चक्रं प्रति संपूर्णम् अवधानं भवतु। हस्ताभ्याम् उपरि भारम् अङ्गुलयः वक्षसि प्रति आनमिताः। कूर्परं शरीरसमीपे। स्कन्धौ अवकर्षतु। ग्रीवा सरलं। पार्श्वभागं शिथिलं। कौशल्यचतुष्टयं पालयतु। तिष्ठतु। वक्षसो अग्रभागे भारं व्यक्तं भवति। भारं वक्षसो अस्ति। शनैः शनैः शिथिलयतु। काः स्नायवाः शिथिलीभवन्ति एतत् अवलोकयतु। विश्रमतु। शृणोतु। वक्षसो आयम्यता वर्धते। मनः स्थिरं, शरीरं शान्तं च भवति। निसर्गे विद्यमानं सूर्योदयस्य चैतन्यं शरीरे स्फुरितम् अस्ति। ओ
कवये नमः। श्वसतु। अवधानं संपूर्णतया विशुद्धचक्रं प्रतिभवतु। हस्तो ऊर्ध्वं कूर्पुरं सरलं, शरीरम् ऊर्ध्वदिशायाम् आततं, पार्श्वभागं शिथिलम्। इदानीं हस्तौ स्कन्धाभ्यां पार्श्वे, ग्रीवां स्कन्धयोः धरतु, पार्श्वभागं शिथिलम्। तिष्ठतु। वक्षसोः अग्रभागे आततिः, कौशल्यचतुष्टयम् अनुभवतु। हस्तौ सरलौ, शनैः शनैः शिथिलयतु। विश्रमतु, शृणोतु। शरीर अवयवेषु वर्तमानाः अन्तर्गताः बाह्यस्य शोधः न्यूनीभवति। सर्वस्नायवः शिथिलाः भवन्ति। श्वसनप्रक्रिया सशक्ता भवति। ॐ सूर्याय नमः। उच्छ्वसतु। यावत् शक्यम् अवनमतु। पृष्ठतः पुरतः अवनम्य शरीरं समरेखं स्थापयतु। कटिप्रदेशस्य सर्वस्नायुः शिथिलीकरोतु। पार्श्वभागः शिथिलीकरोतु। उच्छ्वसतु। वक्षोपरि हनुः स्थापयतु। स्वाधिष्ठानचक्रम् उन्नमयतु। पार्श्वभागं शिथिलम्। तिष्ठतु। कटिप्रदेशे आततिः, कौशल्यचतुष्टयम् अनुभवतु। शनैः शनैः शिथिलीभवतु। विश्रमतु, शृणोतु। सर्वप्रकारकाः जलदोषाः दूरीभवन्ति। उदरे विद्यमानाः विजातीयद्रावाः अग्रे प्रसरन्ति। क्षुधा वर्धते। शरीरपोषणं सुष्ठु भवति। ॐ भानवे नमः। श्वसतु। शरीरस्य सम्पूर्णभारः दक्षिणजानुपरि तथा च वाम अग्रपादस्य उपरि। पार्श्वभागं शिथिलम्। ग्रीवां पृष्ठे नुदतु। नेत्रे ललाटे, दृष्टि आकाशे पृष्ठभागे। पार्श्वभागं शिथिलम्। तिष्ठतु। ग्रीवा स्कन्धौ दक्षिणवङ्क्षणानाम् उपरि आततिः अस्ति। कौशल्यचतुष्टयम् अनुभवतु। आततिं शिथिलीकरोतु। विश्रमतु, शृणोतु। विकृतविचारैः मुक्तता भवति। मानसिकस्वास्थ्यं, बुद्धिः, स्मरणशक्तिः उद्दीपिता भवन्ति। शारीरिक तथा च बौद्धिककौशल्ये आत्मविश्वासः वर्धते। ॐ खगाय नमः। संपूर्ण शरीरे आततिः, सूचना न सन्ति। ॐ
कृष्णे नमः। कटिभागे आततिः सूचना न सन्ति। ॐ हिरण्यगर्भाय नमः। अधोदराम् आततिः सूचनाः न सन्ति। ॐ मरीचये नमः। कटिभागे आततिः सूचना न सन्ति। ॐ आदित्याय नमः। ग्रीवा स्कन्धौ वामवंक्षणानाम् उपरि आततिः सूचना न सन्ति। ॐ सवित्रे नमः। कटिभागे आततिः सूचना न सन्ति। ॐ अर्काय नमः। वक्षभागे आततिः सूचना न सन्ति। ॐ भास्कराय नमः। स्कन्धौ ग्रीवा वक्षभागेषु आततिः सूचना न सन्ति। द्वितीयगणः त्रय अधिक एकः सूर्यनमस्कारः। अग्रिमत्रयाणां सूर्यनमस्काराणाम् आचरणसमये यावत् आततिः भारं च शरीरसुसह्यं तावदेव भवतु। अष्टम सूर्यनमस्कारस्य प्रभावयुक्त आचरणाय शरीरस्य आराधनां करोतु। द्वितीयगणस्थं चतुर्णां कौशल्यानां प्रत्येक आसने कृत्वा प्रतिदिनं 4 × 3 + 1 सूर्यनमस्काराः न्यूनात् न्यूनं सप्ताहत्रयं करोतु। श्राव्यसान्द्रमुद्रिका इति पुस्तकस्य सन्दर्भरूपेण आश्रयतु। सूर्यनमस्काराणां सज्जता स्थितिः। चरणौ सन्निधौ पादमूलेन सह पादमूलं पादाङ्गुष्ठेन सह पादाङ्गुष्ठः हस्तौ नमस्कारस्थित्याम्। ॐ
प्रथम सूर्यनमस्कारस्य तंत्रम्। प्रत्येक आसनस्य उद्देश्यम् अवगम्य तस्य पूर्तये प्रत्येक क्रिया करणीया। एकम् उरसः कुञ्चनीयता वर्धनीया। द्वे शरीराय ऊर्ध्वम् आततिः प्रयोजनीयम्। त्रीणि स्वाधिष्ठानचक्रम् उन्नमनीयम्। चत्वारि दक्षिणतः आततव्यम्। मस्तकं पृष्ठदेशे प्रक्षेपणीयम्। पंच शरीरं पृष्ठदेशे कर्षणीयम्। षट् नाभिचक्रम् ऊर्ध्वम् उन्नमनीयम्। सप्त व्यत्यासतोरणं करणीयम्। अष्टम तोरणाकारा शरीरस्थितिः स्थापनीयम्। नव वामभागम् आततव्यम्। मस्तकं पृष्ठदेशे प्रक्षेपणीयम्। दश स्वाधिष्ठानचक्रम् उन्नमनीयम्। एकादश उरसः कुञ्चनीयता वर्धनीया। द्वादश ग्रीवा पृष्ठदेशे उरसः उद्ग्रहणम्। ॐ पूष्णे नमः। द्वितीय सूर्यनमस्कारस्य तंत्रम्। आसनस्य उद्देश्यम् अवगम्य तस्मिन् आसने वर्तमानं मूलतत्त्वं ज्ञात्वा शरीरे तस्य कार्यं प्रभावितं करणीयम्। एकं वायुतत्त्वम्। द्वे अवकाशतत्त्वम्। त्रीणि जलतत्त्वम्। चत्वारि आकाशतत्त्वम्। पंच अवकाशतत्त्वम्। षट् अग्नितत्त्वम्। सप्त जलतत्त्वम्। अष्ट अवकाशतत्त्वम्। नव आकाशतत्त्वम्। दश जलतत्त्वम्। एकादश वायुतत्त्वम्। द्वादश वायुतत्त्वम्। आकाशतत्त्वम्। अवकाशतत्त्वं च। ॐ हिरण्यगर्भाय नमः। तृतीय सूर्यनमस्कारस्य तंत्रम्। तस्य प्रत्येक आसनस्य उद्देश्यं मूलतत्त्वं तथा च पंचप्राणान् प्रति अवधानं दत्त्वा शरीरस्थं तेषां कार्यं प्रभावितं करणीयम्। एकं प्राणः। द्वे व्यानः। त्रीणि अपानः। चत्वारि उदानः। पंच व्यानः। षट् समानः। सप्त अपानः। अष्ट व्यानः। नव उदानः। दश अपानः। एकादश प्राणः। द्वादश प्राण उदान व्यानाः। इदानीं किञ्चित् विरामः।
द्वितीयविभागस्थं चतुर्णां सूर्यमन्त्राणां चिन्तनं कुर्मः। चिन्तनसमये दीर्घश्वसनम् अविरतं करोतु। हस्तो कटिदेशे स्थापयतु। ओम खगाय नमः। ख इति शब्दस्य अर्थम् आकाशः अस्ति। गम इत्यस्य च गमनम्। सूर्यतेजः सर्वदा सर्वत्र पूर्णांशेन एकस्मिन्नेव समये उपस्थितं भवति। एतत् विश्वोत्पत्तेः मूलतत्त्वम् अस्ति। अस्य महारुद्रस्य सेवाव्रतीं भवितुं हे प्रभो सूर्यनारायण अहं तुभ्यं प्रार्थये। अविरतं दीर्घश्वसनम्। ओम पूषणे नमः। पूषण इति शब्दस्य अर्थं य भरणं पोषणं करोति। अस्माकं अस्तित्वाय प्राणतत्त्वस्य अर्थात सूर्यतेजसः वैश्विकशक्तेः आवश्यकता निर्णायका। एतया अग्नोपासनया मह्यं संपूर्णम् आरोग्यं दीर्घायुष्यं च लभेत्। एतदर्थम् अहं प्रार्थये। अविरतं दीर्घश्वसनम्। ओम हिरण्यगर्भाय नमः। अस्य सुवर्णविश्वस्य जन्म हिरण्य अंडात् जातम्। संपूर्णविश्वस्य निर्मितिः ब्रह्मानन्दात् सज्जाता। अस्मिन् विश्वे प्रत्येक जीव निर्जीव परमसुखकारी अस्ति। एषा अनुभूति मया अनुभूयतां मम दुःखं दारिद्र्यं शोकं चिन्तां भयं भ्रमम् अपाकर्तुम् अहं प्रार्थये। अविरतं दीर्घश्वसनम्। ओम मरीचये नमः। मरीच इत्यस्य शब्दस्य अर्थं मृगजलम् इति। सौर ऊर्जया सूर्यकिरणैः च मरुस्थले जलाभासं भवति। अस्माकम् आयुष्ये सर्वप्रकाराणां मृगजलानां कर्ता कारयिता सूर्यनारायणमेव अस्ति। य मोहजालस्य स्वामी स सूर्यनारायणः मम अज्ञानम् अपाकृत्य अन्तिमसत्यस्य मार्गं प्रकाशितं कुर्यात् इत्यर्थे अहं प्रार्थये। इतः परं चतुर्णां सूर्यमन्त्राणां चिन्तनम् अग्रिमभागे कुर्मः। ओम मरीचये नमः। एनम् अष्टं सूर्यनमस्कारं वयं नियन्त्रितगत्या कुर्मः। प्रत्येकस्य आसनस्य आचरणसमये तस्य उद्दिष्टं मूलतत्त्वं प्राणतत्त्वं च एतान् प्रति अवधानं दत्वा क्रिया करोतु। तथा च अष्टम सूर्यनमस्कारस्य तन्त्रस्य पालनं करोतु। प्रत्येकसमये द्विवारं यत्नं करोतु। प्रत्येक यत्नसमये श्वासम् उच्छ्वासं प्रति अवधानं ददातु। ओम मित्राय नमः। हनुमत्कूर्दनम्। सूचना न सन्ति। ओम रवये नमः। मुद्गराघातः। सूचना न सन्ति। ओम
सूर्याय नमः। महिषासुरे उत्पतनम सूचना न सन्ति। ओम भानवे नमः। धावितुं सज्जता सूचना न सन्ति। ओम खगाय नमः। उच्छ्वसतु अवधानं विशुद्धचक्रं प्रति भवतु। हस्तयो उपरि शरीरस्य भारं भवतु। हस्ताभ्यां भूमिं नुदतु। स्कन्धौ उद्गृह्णातु। अग्रपादाभ्यां शरीरं पृष्ठतः आकृष्यतु। पार्श्वभागं शिथिलं तिष्ठतु। महाकायः मकरः अग्रपादं स्थापयितुं सज्जः। शिथिलं भवतु। पुनरेकवारं यत्नं करोतु। विश्रमतु। शृणोतु। प्रतिरन्ध्रम् आतत्य व्रणस्थं पूयः चक्षुर्मलं निस्सरति। मुखस्थं पीटिकाः चर्मतरङ्गाः शिथिलाः भवन्ति। नेत्रे परितः कृष्णवलयानि दूरीभवन्ति। ओम पूष्णे नमः। कूर्पुरे शरीरसंलग्ने जानुद्वयं गुल्फो च बद्धाः। हनुः उरसा लग्नम्। उच्छ्वास्य मणिपूरचक्रं दृढतया उन्नयतु। तिष्ठतु। उत्पन्नम् आततिं शिथिलीकुर्वन्तु। उदरं भूमौ स्पर्शयतु। त्रिवारं सामान्यतया श्वसतु। पुनरेकवारं यत्नं कुर्मः। प्रारम्भं करोतु। महावेगेन उच्छ्वसतु। कुक्षिम् अन्तर्भागे कर्षतु। पृष्ठास्थीन् संलग्नीकरोतु। पार्श्वभागं शिथिलं भवतु। तिष्ठतु। समानवायोः आण्विकमूलकारिका सिद्धाः। शिथिलं भवतु। उदरं भूमौ स्पर्शयतु। विश्रमतु। शृणोतु। श्वासरोगः अर्शोरोगः सन्धिवातः सर्वप्रकारकाः पचनविकाराः दूरीभवन्ति। मुखं कान्तियुक्तं भवति। केशाः अतिकृष्णाः नेत्रे तेजस्विने भवतः। आरोग्यं कार्यक्षमता च भद्रतरा भवति। ओम हिरण्यगर्भाय नमः। दीर्घं श्वसतु। अग्रपादम् उपयोज्य शरीरं पुरतः कर्षतु। विपरीततोरणाकारा शरीरस्थितिः भवतु।
स्वाधिष्ठान चक्रस्य स्नायवाः शिथिलीकरोतु। उदरम् अधोदरा पार्श्वभागाः शिथिलः भवतु। तिष्ठतु। ताले नर्तितुं नागराजः सज्जः। पुनरेकवारं यत्नं करोतु। विश्रमतु। शृणोतु। दौर्बल्यं न्यूनी भवति। मस्तिष्कं रसरक्तसंवहनं भद्रतरं भवति। निद्रानाशः दूरी भवति। पृष्ठास्थिनः आयम्यता वर्धते। ॐ मरीचये नमः। उच्छ्वसतु। हस्तपादैः भूमिं नुदतु। स्वाधिष्ठान चक्रम् उद्गृह्णातु। जानुद्वयं सरले अवधानं ग्रीवां प्रति भवतु। पार्श्वभागं शिथिलं। तिष्ठतु। अनन्ते अनुसन्धानं स्थापयतु। सर्वाम् आततिं शिथिलीकरोतु। पुनरेकवारं यत्नं करोतु। विश्रमतु। शृणोतु। शरीरस्थाः सर्वस्नायवः शिथिलाः भवन्ति। स्नायुगतं काठिन्यं शनैः शनैः न्यूनी भवति। सन्धिगतः शोधः न्यूनी भवति। तेषाम् आयम्यता वर्धते। ॐ आदित्याय नमः। धावितुं सज्जः। सूचना न सन्ति। ॐ सवित्रे नमः। सर्वविकारेषु आक्रमितुं सज्जः। सूचनाः न सन्ति। ॐ अर्काय नमः। हनुमत्कुर्दीन्तुं सज्जः। सूचनाः न सन्ति। ॐ भास्कराय नमः। ज्ञान समर्पण वैराग्याणि। सूचनाः न सन्ति। तृतीय गणः। त्रय अधिकम् एकः सूर्यनमस्कारः। अग्रिमत्रयाणां सूर्यनमस्काराणाम् आचरणसमये यावत् आततिः भारं च शरीरसुसह्यं तावदेव भवतु।
श्वासानुगतं तालानुसारेण शरीरस्थितिः परिवर्तयतु। तृतीयगणस्थं चतुर्णां कौशल्यानाम् उपयोजनं प्रत्येक आसने कृत्वा प्रतिदिनं 4 × 3 + 1 सूर्यनमस्काराः न्यूनात् न्यूनं सप्ताहत्रयं करोतु। श्राव्यसान्द्रमुद्रिका इति पुस्तकस्य सन्दर्भरूपेण आश्रयतु। सूर्यनमस्काराणां सज्जता स्थितिः। चरणौ सन्निधौ पादमूलेन सह पादमूलं पादाङ्गुष्ठेन सह पादाङ्गुष्ठः हस्तौ नमस्कारस्थित्याम्। ॐ आदित्याय नमः। प्रथम सूर्यनमस्कारस्य तन्त्रम्। आसने शरीरस्य यस्मिन् भागे आततिं भारं च प्रयुक्तम् अस्ति तस्य विरुद्धभागे वर्तमानाः स्नायवः कार्यरताः करणीयाः। आततिभारयोः प्रारम्भं कुतः भवति तथा च अन्तः कुत्र भवति एतत् ज्ञातव्यम्। 1 उरसि 2 कंठे उरसी च 3 उदरे 4 ललाटे 5 कंठे 6 कटिदेशे 7 कुक्षौ 8 कंठे हस्तपादतलेषु च 9 ललाटे 10 उदरे 11 उरसि 12 उरसि ललाटे च। ॐ सवित्रे नमः। द्वितीय सूर्यनमस्कारस्य तन्त्रम्। आसनसमये शरीरस्य गुरुत्वमध्यं ज्ञात्वा अन्तर्भूता प्रत्येककृतिः करणीयाः। 1 अनाहतचक्रात् सरलरेखायां भूमौ 2 विशुद्धचक्रात् सरलम् 3 स्वाधिष्ठानचक्रात् सरलरेखायां 4 आज्ञाचक्रात् सरलरेखायां विशुद्धचक्रात् सरलरेखायां मणिपूरचक्रात् सरलरेखायां 7 स्वाधिष्ठानचक्रात् सरलरेखायां 8 विशुद्धचक्रात् सरलरेखायां 9 आज्ञाचक्रात् सरलरेखायां 10 स्वाधिष्ठानचक्रात् सरलरेखायां 11 अनाहतचक्रात् सरलरेखायां 12 विशुद्धचक्रात् सरलरेखायां ॐ अर्घाय नमः। तृतीय सूर्यनमस्कारस्य तन्त्रम्। प्रत्येक आसनसमये कस्य पृष्ठास्थिन उपयोजनं भवति एतत् अवलोकयतु। 1 पृष्ठस्य 2 ग्रीवायाः
त्रीणि पृष्ठजाहस्य, चत्वारि ग्रीवायाः, पञ्च अखिलकशेरोः, षट् कटिभागस्य, सप्त त्रिकास्तिनः, अष्ट कटिभागस्य, नव ग्रीवायाः, दश पृष्ठजाहस्य, एकादश पृष्ठस्य, द्वादश पृष्ठस्य तथा ग्रीवायाः। इदानीं किञ्चित् विरामः। तृतीयगणस्थं चतुर्णां सूर्यमन्त्राणां चिन्तनं कुर्मः। चिन्तनसमये दीर्घश्वसनम् अविरतं करोतु। हस्तौ कटिदेशे स्थापयतु। ओम आदित्याय नमः। आदित्य इति शब्दस्य अर्थम् आदित्ये अपत्यम्। वयं सर्वे आदिशक्ते अपत्यानि। मातृगर्भे एव अस्मान् वातम् आसेवनेन पुष्टिकरं प्राणतत्त्वं लभते। एतत् प्राणतत्त्वम् अस्माकम् आदिमाता अस्ति। अस्माकं कुलदैवतम् अस्ति। अस्माकं शरीरे यावत् आदिमाताः दैवीकृपायाः स्नेहातिशायाः भवति तावदेव अस्माकम् अस्तित्वं भवति। तस्याभावे अस्तित्वम् उपशमति। कुलदेवतायाः अखण्डितं कृपाछत्रं भवतु इत्यर्थम् अहम् अस्य आदिनारायणस्य प्रार्थनां करोमि। अविरतं दीर्घश्वसनम्। सवित्रे नमः। सवितृ इति शब्दस्य अर्थं जमदात्री माता इति। सूर्यनारायणः सर्वोत्पादकः अस्ति। चलाचलसृष्टे जन्मदाता अस्ति। तेन विना निसर्गस्य तथा च निसर्गस्थं जीवसृष्टे अस्तित्वं शून्यम् अस्ति। मम मातृभूमे सेवायै, मम मातुः अखिल अपेक्षाणां पूर्तये मह्यं शक्ति सामर्थ्यं लभेत इत्यर्थम् अहं प्रार्थये। अविरतं दीर्घश्वसनम्। ओम अर्काय नमः। अर्क इति शब्दस्य अर्थं क्वाथ इति। कश्चित् पदार्थस्य संहतीकरणेन शैथीकरणेन च सिद्धं रसायनं क्वाथ। पदार्थे वर्तमानम् अशुद्धत्वम् अनावश्यकं तत्त्वं च अग्नियोगेन अपाक्रियते। तेन तस्मादेव पदार्थात् शुद्धं प्रभावपूर्णम् औषधं निर्माणं भवति। एवमेव सूर्यतेजसः योगेन शरीररूपी घटं भर्जनं कृत्वा दृढं भूयात् इत्यर्थम् अहं सूर्योपासनां करोमि। अयं ज्ञानसूर्यः मम जीवनं प्रकाशमानं कुर्यात् इत्यर्थम् अहं प्रार्थये। ओम भास्कराय नमः। अविरतं दीर्घश्वसनम्। भास्कर इति शब्दस्य अर्थं भासमानः, प्रकाशमानः इति। प्रकाशः ज्ञानविज्ञानस्य पक्वतायाः प्रतीकम्। प्रज्ञानं ब्रह्मम् इति ऋग्वेदस्य घोषवाक्यम्। अनेन प्रखरेण स्वयं प्रकाशितेन ज्ञानतेजसा मम रोग व्याधि विकार व्यसनानि भस्मीकृतानि भवेयुः। अकाल मृत्यो मम मुक्तता भवेत्। एतदर्थं
हे प्रभो सूर्यनारायण, वचसा मनसा दृष्ट्या सर्वभावेन समर्पितवृत्त्या अहं तुभ्यं प्रार्थये. ओम भास्कराय नमः. एनं 12 सूर्यनमस्कारं वयं नियन्त्रितगत्या कुर्मः. शरीरस्य विरुद्धपक्षे निर्मिता आततिं भारं तथा च गुरुत्वमध्यं पृष्ठास्थीनाम् उपयोजनं च अवलोकयतु. एवमेव 12 सूर्यनमस्कारस्य तन्त्रं तथा च तेन प्रभाविताः अवयवाः एतदपि अवलोक्यतु. श्राव्यसान्द्रमुद्रिका इति पुस्तकस्य सन्दर्भम् आश्रयतु. एनं सूर्यनमस्कारं वयं नियन्त्रितगत्या कुर्मः. प्रत्येक आसने श्रेष्ठां स्थितिं प्राप्तुं श्वासप्रणालीम् अवलोक्य त्रिवारं यत्नं करोतु. सूर्यमन्त्रस्य उच्चारानन्तरं प्रत्येक आसनस्य प्रारम्भं करोतु. ॐ मित्राय नमः. सूचनाः न सन्ति. ॐ रवये नमः. सूचनाः न सन्ति. ॐ सूर्याय नमः. सूचना न सन्ति. सूचनाः न सन्ति. ॐ खगाय नमः. सूचनाः न सन्ति. ॐ पूष्णे नमः. सूचना न सन्ति. ॐ हिरण्यगर्भाय नमः. सूचनाः न सन्ति. ॐ मरीचये नमः. सूचनाः न सन्ति. ॐ आदित्याय नमः. एषा भानवे नमः इत्यस्याः चतुर्था शरीरस्थितिः. श्वसतु. शरीरस्य अखिलं भारं वामजानुपरि तथा च दक्षिण अग्रपादे भवतु. दक्षिणपादं पार्श्वे तनोतु. मस्तकं पार्श्वे नुदतु. नेत्रे ललाटे प्रसारयतु. दृष्टिः आकाशे पार्श्वे भवतु.
पार्श्वभागं शिथिलं तिष्ठतु आततिं मुक्तं करोतु पुनरेकवारं यत्नं करोतु। ॐ सवित्रे नमः। एषा सूर्याय नमः इत्यस्याः तृतीया शरीरस्थितिः अस्ति। हस्तौ भूम्यां दृढं स्थापयतु, उच्छ्वसतु, स्वाधिष्ठान चक्रम् उद्गृह्णातु, जानुद्वयम् अवनमितम् आलम्, कटिप्रदेशस्य स्नायवः शिथिलाः, पुनः उच्छ्वसतु, हनुम् उरसा लग्नं स्थापयतु, जानुद्वयं सरलीकर्तुं, स्वाधिष्ठान चक्रम् उद्गृह्णातुं, स्वाधिष्ठान चक्रम् उद्गृह्णातुं प्रयततु, पार्श्वभागं शिथिलं तिष्ठतु, शिथिली भवतु, पुनरेकवारं यत्नं करोतु। ॐ अर्काय नमः। एषः मित्राय नमः इत्यस्य प्रथमा शरीरस्थितिः अस्ति। श्वसतु, अवधानं पूर्णतया अनाहतचक्रं प्रति भवतु, हस्तौ उपरि भारम्, अङ्गुलयः वक्षसि प्रति अनामिताः, कूर्पुरं शरीरस्य समीपं, स्कन्धौ अवकर्षतु, ग्रीवा सरलं भवतु, पार्श्वभागं शिथिलं भवतु, तिष्ठतु, शनैः शनैः शिथिली भवतु, पुनरेकवारं यत्नं करोतु। ॐ भास्कराय नमः। आसनसमये सर्वसाधारणतया श्वसतु, सम्पूर्णम् अवधानम् आज्ञाचक्रं प्रति भवतु, हस्तौ उपरि भारं ददातु, मस्तकं पार्श्वे नुदतु, हस्ताभ्यां विशुद्धचक्रं गृहीत्वा वक्षाध्मानं स्वीकरोतु, पार्श्वभागं शिथिलं भवतु, तिष्ठतु, शिथिली भवतु, पुनरेकवारं यत्नं करोतु। यदा आसनं पूर्णं भवेत् तदा मुद्रासमये आरामस्थितिः भवतु, स्नायूनाम् आततिः भारः च अपाकरोतु। एषः सूर्यनमस्कारः आदित्याय नारायणः सर्वभावेन समर्पितं करोतु। समर्पणस्य सूर्यनमस्कारः। ॐ मित्ररविसूर्यभानु खगपूषा हिरण्यगर्भमरीचिः आदित्यसवितरार्कभास्करेभ्यो नमो नमः। ओम श्री सवितृ सूर्यनारायणाय नमो नमः। प्रत्येक आसने विश्रांति स्थिते अनन्तरं सूर्यमन्त्रम् उच्चारणस्य स्थानम् अवलोकयतु। प्रारम्भं करोतु।
एकम द्वे त्रीणि चत्वारि पंच षट् सप्त अष्ट नव दश एकादश द्वादश। समर्पणस्य श्लोकः। आदितस्य नमस्कारान् ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते। नमो धर्मविधानाय नमस्ते कृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः। अनेन सूर्यनमस्काराख्येन कर्मणा भगवान् श्री सविता सूर्यनारायण प्रियतां न मम। हरि ओं तत्सत् ब्रह्मार्पणमस्तु। अकाल मृत्युहरणं सर्वव्याधि विनाशनं सूर्य पादोदकं तीर्थं जठरे धारयाम्यहम्। वज्रासने उपविश्यतु। अष्टांग नमस्कार कृतिं करोतु। अवधानं संपूर्णतया स्वादिष्टान चक्रं प्रति भवतु। स्वादिष्टान चक्रं परिताः स्नायवाः शिथिलीकरोतु। श्वसनम् उच्छ्वसनं सामान्यतया भवतु। भवन्तः मातुः उत्साहपूर्णं प्रमोदितं मुखं मनःपटले पश्यतु। गुरुवन्दनस्य श्लोकं वदतु। जगति विद्यमानान् सर्वसमर्थभक्तान् सूर्यनमस्कार साधकान् मम साष्टांग नमस्कारम्। जय जय रघुवीर समर्थ। दीर्घं श्वसित्वा सरलं तिष्ठतु।